முருகனுக்கு, ஞானவேல் முருகனுக்கு. द्रक्षारुद्राक्षमाणा प्रकटित विभवा जाम्भवा मूर्तिभेदाः रुद्रा श्रीरुद्रसूक्त प्रकटित विभवा नप्रयच्छन्त सौख्यम् सञ्च मे मयश्च मे प्रियञ्च मे नु कामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे तेजश्च मे वस्यश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतश्च मे विश्वञ्च मे महश्च मे संविश्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे सीरञ्च मे लयश्च बलतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवातश्च मे दीर्घायुष्मञ्च मे नभित्रञ्च मे भयञ्च मे सुतञ्च मे शयनञ्च मे सूता च मे सुदिनञ्च मे। ॐ शान्ति शान्ति शान्तिः। ॐ नमो भगवते रुद्राय। नमस्ते रुद्रमन्यमरुतो दैशवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः। या दैडः शिवतमा शिवं बभूवते धनः। शिवा श्रव्या यातवतया नो रुद्रमृडया। या ते रुद्रशिवा गोपादृशन्दहार्यः। तैनं विश्वाभूतानि सदृष्टामृडयादिनः। नमो हस्पतीरग्रीवाय दहन्नाक्षाय मेढुषे। अतो जयस्य सत्त्वानां नमः। नमस्ते धन्वनस्तोभयोरार्तियोर्या। यास्तदेहश्रीभगवन्तराजा भगवोगत। नवदत्ति धनस्वमसहस्राकृते भव। नमस्ते दायानादाय धन्वने नमो बाहुभ्यां तव धन्वने हरिते धन्वनो हेतिरस्मान् वृणक्त विश्वतः। अतो ये विलुप्तवारे अस्मन्नधे हितम्। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः वसूनां पतये नमो नमः सस्मिञ्जराय द्विषीमते पतीनां पतये नमो नमो बभ्लुसाय व्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथाविने क्षेत्राणां पतये नमो नमः सोदाय हत्याय वनानां पतये नमो नमो रोहिताय स्तपतये नां पतये नमो नमो मन्त्रिणे वानिजाय कक्षाणां पतये सन्नहेभ्यश्च वो नमो नमस्तक्षभ्यो वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुज्येष्ठेभ्यो निषादेभ्यश्च वो नमो नमः धन्ववृद्धश्च वो नमो नमो मृगयद्भ्यः सनेभ्यश्च वो नमो नमः सभ्यः सपतिभ्यश्च वो नमः। नमो भवाय च रुद्राय च नमः सर्वा अजः क्षमाचराः। नीलग्रीवास्य दिगण्ठादिवगुं रुद्रा उपसृताः। ये वृक्षेषु सस्मिञ्चरा नीलग्रीवा विलोहिताः। ये भूतानामधिपतयो विशिखासः कपर्दिनः। ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान्। ये पथां पतिरक्षय ऐलभृताय व्युधः। ये लीलतां मे हिरण्यं च मे यश्च मे शीशं च मे प्रभुश्च मे श्यामं च मे लोहं च मे घ्नश्च म आपश्च मे वीरुधश्च म ओषधयश्च मे कृष्णभज्यं च मे कृष्णभज्यं च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्तानि प्रथमान्यासन्। देहनागं महिमानः सचन्ते यत्र पूर्वे साध्या सन्ति देवाः। अभ्यः सम्भोधः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तधाति। तस्य त्वष्टा विदधद्रूपवेदि तत्पुरुषस्य विश्वमाजानमग्रे। वेदाहमेतं पुरुषं महान्तम्। आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान् अमृत इह भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे रुद्र प्रचोदयात् अघोरेभ्यो थकोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नादिभवे भवस्व मन्त्रकृद्भ्यो मन्त्रपतिभ्यो भावामृषयो मन्त्रकृता मन्त्रपदयः परादो मन्त्रकृता परादां वैश्वदेवी पादमुद्राजगं शिवामदस्ताज्यष्ठादेवेभ्यः सर्ववेद्भ्यो सर्वविश्वमिदं जगत् सर्वचन्द्रश्च सूर्यश्च सर्वब्रह्मप्रजापति भूतं वदिष्ये भवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्मा अहमिदमुपस्तरणमुपस्तरणमुपस्तरणं मे।